प्रधानमंत्री श्री मोदी फिनलैंड देशस्य प्रधानमन्त्रिणा सना मरिनेन सह शिखरसम्मेलनं कृतवान्। दृश्यश्रव्यपरान्तर्जालीयमाध्यमेन चर्चा जाता। ICT इत्यस्मिन् दूरभाषप्रविधौ अङ्कीयशिक्षायां पर्यावरणसंरक्षणक्षेत्रे च सहयोगं वर्धयितुं सहमति जाता। केन्द्रीय मंत्रिमंडलेन 20,000,000,000 प्रारंभिक राशिना सह विकास वित्त संस्थानस्य स्थापनायै विधेयकम् अनुशंसितम्। वित्तमंत्री निर्मला सीतारमणः उक्तवती यत् सर्वेषां वित्तकोषाणां निजीकरणं न भविष्यति। रेलमंत्री उक्तवान् यत् सेवां वर्धयितुं निवेशस्य स्वागतम् अस्ति, परन्तु रेलविभागस्य निजीकरणं न भविष्यति। संसदा चिकित्सकीय गर्भपात संशोधन विधेयकं पारितम्। 24 सप्ताहं यावत् गर्भपातस्य अनुमतिः प्रदत्ता। असम, पश्चिम बंगाल, तमिलनाडु, केरल, पुदुचेरी विधानसभायाः निर्वाचनप्रचारः तीव्रगत्या प्रचलति। वरिष्ठ भाजपा नेता अमित शाहः असम प्रदेशस्य माजुलियायां डिब्रूगढ़े जनसभाः करिष्यति। महाराष्ट्र गुजरातानन्तरं मध्यप्रदेशेन अपि कोविड संक्रमणम् अवरोद्धुं पदक्षेपाः समुत्थापिताः। भोपाले, इन्दौरे च अद्य आरभ्य रात्रौ सञ्चरणनिरोधः भविष्यति। महाराष्ट्र तमिलनाडुना सह देशस्य 8 राज्येषु संक्रमणे तीव्रगतिः दृश्यते। अधुना क्रीडाजगतः वार्ता। इंग्लैंडं विरुध्य तृतीया 20-20 क्रिकेट स्पर्धा अहमदाबादे अभवत्। क्रीडापरिसरे दर्शकाः न आसन्। एतस्यां स्पर्धायां क्रीडकद्वयस्य हानिपुरस्सरम् इंग्लैंडदेशः विजितः। अभिवादये, अहमस्मि आशीषः। अत्र भवतां भवतीनां च स्वागतं DD न्यूज़ वार्ताप्रसारणे अस्मिन्। अथ वार्ताः। प्रधानमंत्री श्री नरेंद्र मोदी फिनलैंड देशस्य प्रधानमन्त्रिणा सह शिखरसम्मेलनं कृतवान्। दृश्यश्रव्यमाध्यमेन चर्चा अभवत्। दूरभाष तकनीक पर्यावरण संरक्षण सदृशेषु विविधक्षेत्रेषु मिलित्वा कार्यं करिष्यन्ति इत्यस्मिन् विषये सहमति जाता। इस पैंडेमिक के दौरान भारत ने अपने डोमेस्टिक संघर्ष के साथ साथ विश्व की जरूरतों का भी ध्यान रखा है। पिछले साल हमने 150 से अधिक देशों को दवाइयां और अन्य आवश्यक सामग्री भेजे थे, और हाल में हमने लगभग 70 देशों को भारत में बनी वैक्सीन्स की 58 मिलियन से अधिक डोजेज पहुंची है। मैं आपको आश्वासन देना चाहता हूं कि हम अपनी क्षमता के अनुसार पूरी मानवता को आगे भी सपोर्ट करते रहेंगे। फिनलैंड देशस्य प्रधानमन्त्रिणा सना मरिनेन श्री मोदिनः नेतृत्वं प्रशंसितम्। फिनलैंड देशस्य प्रधानमन्त्रिणा कोरोना रोगं नियन्त्रयितुं भारतदेशस्य प्रयासाः अपि प्रशंसिताः। केषुचित् क्षेत्रेषु परस्परं मिलित्वा सहयोगः अपि वर्धयिष्यते। I want to recognize the efforts of India in extensive vaccination program, and you are among the world leading vaccine manufacturers. I see that we have good commercial cooperation possibilities with India in the field of technology and research. I expect the fresh memorandum of cooperation between the Finnish and Indian ministers of environment that it will be implemented ambitiously. Finland and India are natural partners in the field of new technology, the field of cooperation where I believe can do a lot together with India and learn from each other. We can promote international rule-based system, sustainable development and combating climate change together. देशस्य रूपरेखा विकासे तीव्रता भवेत् इति लक्ष्यम् अधिकृत्य प्रधानमन्त्रिणा मोदिना अद्य एकः बृहद् निर्णयः स्वीकृतः, यस्यान्तर्गतं DFI इति विकास वित्त संस्थानस्य निर्माणं भविष्यति, येन माध्यमेन रूपरेखा परियोजनायै धनन्यूनता न भविष्यति।
अस्मिन् वर्षे 20,000,000,000 व्ययः भविष्यति। प्रशासनेन स्पष्टीकृतं यत् निजीकरणप्रक्रियायां कर्मचारिणां हितरक्षा भविष्यति। If you kindly have a look at the public sector enterprise policy which we have come out with and identified those core sectors in which the presence of public sector enterprises will still continue, even financial sector is in it. So, to immediately, quickly conclude saying, oh, every bank is going to be sold off, is not right. And even whether it is banks or any other privatization, I want to take this opportunity to tell through you, the media, that the interest of the workers, interest of those who have put in services over the decades will absolutely be protected. Whether it is their salaries, whether it is their scale, whether it is their pension, it will all be taken care of. And above all, the first premise that I would like to put before you is even when we speak of privatization or disinvestment, we recognize that each one of those units perform for the economy. So if there is a coal unit or a thermal unit, संसदः उभयोः सदनयोः मंगलवासरे अत्यधिकं कार्यजातं दृष्टम्। प्रश्नकाले मंत्रालय संबद्ध प्रश्नोत्तरस्य सत्रम् अभवत्। अन्य विधेयकेषु अपि चर्चा अभवत्। लोकसभायां चर्चावसरे रेलमन्त्रिणा स्पष्टीकृतं यत् रेलविभागस्य निजीकरणं न भविष्यति। राज्यसभायां केन्द्रीय जलशक्ति मन्त्रिणा उक्तं यत् गंगा प्रदूषण मुक्ता भवेत्। अस्मिन् दिशि कार्यं तीव्रगत्या प्रचलति। प्रधानमंत्री नरेंद्र मोदी अस्य मासस्य 26-27 दिनाङ्के बांग्लादेशस्य यात्रां गमिष्यति। प्रधानमन्त्रिणः इयं यात्रा तिस्रः युगान्तरकारी घटनायाः स्मरणोत्सवस्य सन्दर्भे अस्ति। एषः बांग्लादेशस्य राष्ट्रपिता बंगबन्धु शेख मुजीबुर रहमानस्य जन्मशताब्दी अवसरः। पुनश्च भारत बांग्लादेशयोर्मध्ये राजनीतिकसम्बन्धी स्थापनायाः 50 वर्षापूर्ति अवसरः। प्रधानमंत्री मोदी मार्च मासस्य 26 दिनाङ्के बांग्लादेशस्य राष्ट्रीय दिवस कार्यक्रमे अतिथिरूपेण भागं ग्रहीष्यति। प्रधानमंत्री मोदी बांग्लादेशस्य प्रधानमंत्री शेख हसीनया सह द्विपक्षीय मेलनं करिष्यति। प्रधानमंत्री मोदी बांग्लादेशस्य राष्ट्रपतिः अब्दुल हमीदेन सह अपि मेलनं करिष्यति। कोरोना प्रकोपानन्तरम् एषा प्रधानमन्त्रिणः मोदिनः प्रथमा यात्रा भविष्यति। प्रधानमन्त्रिणा मंगलवासरे हिरण्या बोहरायाः पुस्तकं द आयरन लेडी ऑफ असम इत्यस्य प्रतिलिपि स्वीकृतम्। प्रधानमन्त्रिणा इयं सूचना स्वीय ट्वीटालेखेन प्रदत्तम्। इदं पुस्तकं चन्द्रप्रभा सकियानी इत्यस्यां विषये अस्ति। प्रधानमन्त्रिणा लिखितं यत् असमस्य विकासे चन्द्रप्रभायाः योगदानम् अतीव महत्त्वपूर्णं वर्तते। नारी सशक्तीकरणे एवञ्च सामाजिक परिवर्तनेपि अस्याः योगदानम् अतुलनीयम् अस्ति। भारतस्य सामाजिक आर्थिक विदेशनीतिः विश्वस्मिन् विश्वे प्रशंसां प्राप्नोति। अस्य प्रदर्शनं ह्यः संसदभवने दृष्टम्। यदा अंतरसंसदीय संघस्य अध्यक्षः मोदी प्रशासनस्य नीतीनां प्रशंसां कृतवान्। संसद भवनस्य केन्द्रीय कक्षे सः सांसदान् सम्बोधयन् उक्तवान् यत् भारतं कोरोना प्रतिरोधी संघर्षे मानवरक्षायै बृहद् भूमिकाम् अनुपालयत्। India is one example to the world because with your courage you take very hard measures, but also because you don't look just for you. Before the vaccine and after the vaccine, you give concrete help to so many nations of our world. Thank you so much for that. येषु 5 राज्येषु विधानसभा निर्वाचनं प्रचलति तत्र राजनीतिः चरमोत्कर्षे अस्ति। यत्र पश्चिम बंगाले भाजपा दलस्य नेतारः प्रचारं प्रसारं कुर्वन्ति तत्रैव तृणमूल कांग्रेस दलम् अपि प्रचारे स्वीयम् उत्साहं प्रदर्शयति।
केरल असम पुद्दुचेरी इत्येषु प्रचारं तीव्रगत्या प्रचलति। पश्चिमबङ्गालस्य पुरुलियायां भारतीयजनतादलस्य रथयात्रायाम् आक्रमणम् अधिकृत्य भाजपादलस्य नेता सूचनाप्रसारणमन्त्री च प्रकाशः जावडेकरः उक्तवान् यत् एतत् आक्रमणं तृणमूल कांग्रेस इति दलस्य निराशां प्रदर्शयति। पश्चिम बंगाल में पुरुलिया में भारतीय जनता पार्टी के रथ यात्रा पर टीएमसी के गुंडों ने हमला किया। टीएमसी के अभिषेक बैनर्जी के रैली के बाद ये ताबड़तोड़ हमला हुआ है और ये डॉक्टर बाबा साहब भीमराव अंबेडकर सम्मान यात्रा थी और उसमें भी उस पर भी हमला करते हैं तो लोकतंत्र का अपमान, डॉक्टर बाबा साहब अंबेडकर का अपमान और पूरी गाड़ी तोड़ देना, फोड़ देना, ये टीएमसी की हताशा है। पश्चिम बंगाल में जो कुछ हो रहा है और हिंसा का जो तांडव हो रहा है, इसके लिए सीधे सीधे बंगाल की मुख्यमंत्री ममता बनर्जी जिम्मेवार है। महाराष्ट्र गुजरातानन्तरं मध्यप्रदेशेन अपि कोविड संक्रमणम् अवरोद्धुं पदक्षेपाः समुत्थापिताः। भोपाले, इन्दौरे च अद्य आरभ्य रात्रौ सञ्चरणनिरोधः भविष्यति। महाराष्ट्र तमिलनाडुना सह देशस्य 8 राज्येषु संक्रमणे तीव्रगतिः दृश्यते। कोरोना रोगं नियन्त्रयितुं देशे का रणनीतिः भविष्यति इत्यस्मिन् विषये अद्य प्रधानमन्त्री श्री नरेन्द्र मोदी राज्यानां मुख्यमन्त्रिभिः सह उपवेशनं करिष्यति। अत्रान्तरे च कोरोना प्रतिरोधी सूच्यौषधस्य अभियानं सुतरां प्रवर्तते। कोरोना रोगं नियन्त्रयितुं च केषुचित् राज्येषु कठोरनियमाः प्रवर्तिताः। महाराष्ट्रे कोरोना संक्रमणं वर्धते, तत्र च इतोपि प्रभावी पदक्षेपान् उत्थापयितुं केन्द्रीय स्वास्थ्य मन्त्रालयेन पत्रं लिखितम्। प्रधानमन्त्रिणः मोदिनः परीक्षा पे चर्चा इति कार्यक्रमेण गतदिनेषु लक्षाधिकाः छात्राः प्रेरिताः अभूवन्। सममेव अस्मिन् वर्षेपि प्रधानमन्त्री मोदी 10-12 कक्षयोः छात्रैः सह परीक्षा पे चर्चा इत्यस्मिन् कार्यक्रमे वार्तां विधास्यति। अस्मिन् मासे दृश्यश्रव्यपरान्तर्जालीय माध्यमेन अयं कार्यक्रमः आयोजितं भविष्यति, यः अस्य कार्यक्रमस्य चतुर्थसोपानं भविष्यति। प्रधानमन्त्रिणा मोदिना परीक्षा पे चर्चा इत्यस्मै कार्यक्रमाय अहमदाबादे छात्राः उत्सुकाः सन्ति। मुझे वैसे काफ़ी ज़्यादा लाभ मिला है उससे। खास करके प्रधानमंत्री जो कहा था कि जो अपनी शिक्षा होती है उसको एक मित्र समझ के हमें उसके साथ वर्तन करना चाहिए और फिर बिल्कुल भी डरना ही चाहिए। जो भी हमारे एग्ज़ाम्स होती है और जो भी हमें सीखना होता है, याद करना होता है, बस मित्र के साथ कैसे हम जो वर्तन करते हैं, अपना जो भी करना चाहिए वही करना चाहिए। बस फिर हम परीक्षा में हम अच्छे मार्क्स ला सकते हैं। उन्होंने हमको कहा था कि पढ़ाई के साथ साथ सह पाठ्यक्रमिक गतिविधियाँ भी बहुत महत्वपूर्ण होती है। तो इसी कारण मैं अपने पढ़ाई के शेड्यूल के साथ अपने हॉबीज़ जैसे म्यूज़िक के लिए भी थोड़ा टाइम स्पेयर करता हूँ। तो इसमें पढ़ाई में कोई नुकसान तो होता नहीं है, पर उतना कंसंट्रेशन और बढ़ जाता है। इंग्लैंडं विरुध्य तृतीया 20-20 क्रिकेट स्पर्धा अहमदाबादे अभवत्। क्रीडा परिसरे दर्शकाः न आसन्। इंग्लैंड देशेन पणक स्पर्धां विजित्य कन्दुकक्षेपः चितः। भारतेन 56-अधिकैकशतमिताः धावनाङ्काः अर्जिताः आसन्। एतस्यां स्पर्धायां क्रीडकद्वयस्य हानिपुरस्सरम् इंग्लैंड देशः विजितः। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।